भृगुशर्मणो नत्रीं भार्गवशर्मणः पौत्रीं आकाशराजशर्मणः पुत्रीं श्री पद्मावती नाम्नीं इमां कन्यां लोकसंरक्षणार्थं वृणीमहे। काश्यपगोत्रोद्भवाय वासुदेवशर्मणो नत्रे नारायणशर्मणः पौत्राय विष्णुशर्मणः पुत्राय श्री श्रीनिवासशर्मणे भार्गवगोत्रोद्भवान् भृगुशर्मणो नत्रीं भार्गवशर्मणः पौत्रीं आकाशराजशर्मणः पुत्रीं श्री पद्मावती नाम्नीं इमां कन्यां धर्म संरक्षणार्थं वृणीमहे। काश्यपगोत्रोद्भवाय वासुदेवशर्मणो नत्रे नारायणशर्मणः पौत्राय विष्णुशर्मणः पुत्राय श्री श्रीनिवासशर्मणे वराय भार्गवगोत्रोद्भवान् भृगुशर्मणो नत्रीं भार्गवशर्मणः पौत्रीं आकाशराजशर्मणः पुत्रीं श्री पद्मावती नाम्नीं इमां कन्यां लोकसंरक्षणार्थं वृणीमहे। समस्यार्थमतिजायमानः कन्धे राजकवयमुन्नयन्ते बाधिजो मनसादे भजन्तः त्याजते इमां जनता भुंसन्गृह्णानीति द्वादशारत्नीरधना भवति भारतमानसाः संवत्सरः संवत्सरमेवावरुन्धे कौञ्जी भवति ऊर्ध्वैमुण्डाः ऊर्ध्वमेवावरुन्धे चित्रानक्षत्रं भवति चित्रं एतद्धर्म यतश्वमेतः समृद्धिः शोभमानः कल्याणः। श्री पद्मावतीताय श्रीनिवास पेरुमाल कल्याण महोत्सवत्तिले उभयधारर पट्टिरेट्टि पट्टुमुरवै कट्टिवराहन् पात्रं पुष्पा